सुर सरस्वती क्षणे तत्परः पोषणे च गृहीतव्रतः व्यासस्य परिवारस्य महामान्याः सदस्याः अस्माकम् आचार्याः संस्कृतशास्त्रस्य वरिष्ठाः पोषकाः प्रचारकाः रक्षणे तत्पराश्च भगीरथायमानाः मन्यः भवन्तः जानन्ति अविच्छिन्न धारया 870 व्याख्यानानि अस्माभिः प्रायोजितानि। तत्र लक्ष्यत्रयं भवति। प्रथमतः कोरोना तापकाले शास्त्रचर्चा माध्यमेन ताप निवारणं समाज कल्याणाय। द्वितीयं कारणं भवति एकस्मिन्नेव पटले आभारतं ये संस्कृत विद्वांसः सन्ति तेषां सर्वेषां दर्शनं शास्त्रीय आलोचनं च। तृतीयतः भवति नेट परीक्षायाम् अथवा JRF परीक्षायां भवतु किंवा वृत्तिनिमित्तं याः परीक्षाः भवन्ति तत्र ये छात्राः नविशाः तेषाम् उपकाराय अनेनैव प्रकारेण लक्ष्यत्रयं पूररीकृत्य अस्माकम् इयं धारा प्रवहति। इयं या ज्ञानगंगायाः धारा सा धारा इदानीं भारतवर्षे सर्वत्रैव प्लाविता अस्ति। सम्पूर्णं भारतवर्षं प्लावयत् स्वज्ञानधारां ज्ञानतरङ्गान् एव सर्वत्र उपस्थापयति। तत्र भवद्विधानां विदुषां साक्षात् आशीर्वादः परमेश्वरस्य च परोक्षाशीर्वादः अस्माकम् उपरि सदा सर्वदा वर्तते। अद्य वयं गच्छामः काव्यशास्त्र श्रृंखलायाः एकं नवीनं तत्त्वम् उद्घाटयितुं विचारयितुम् आकलयितुं च अस्माभिः सह संयुक्ताः सन्ति भारतस्य लब्धप्रतिष्ठा विद्वांसः नागार्जुन विश्वविद्यालयस्य उपकुलपतयः महामान्याः संस्कृत विभागाध्यक्षाः आचार्याः बी वरप्रसाद मूर्ति महोदयाः। इमे आचार्याः शास्त्रतत्त्वनिष्णाताः तलस्पर्शि विद्वांसः सन्ति। कुत्रापि भवन्तः तान् परित्यजन्तु ते झटित्येव समाधानं कृत्वा उपरि आगत्य झटित्येव समाधानं कर्तुं ते सन्नद्धाः सन्ति। अस्माकं सौभाग्यात् ते अद्य अस्माकम् आधारपुरुषत्वेन समागताः सन्ति। सर्वेभ्यः एव आशीर्वाद राशिं प्रदास्यन्ति। अत्र ये आध्यक्ष्यं वक्ष्यन्ति ते न केवलं भारतवर्षे अपितु सम्पूर्णे विश्वे प्रख्याताः सन्ति। विस्तृतकीर्तयः महामहोपाध्याय आचार्य हरिकृष्ण सत्पथि महोदयः। ते अचिरात् एव अस्माकं भवन्ति। अभ्यन्तरे तेषाम् आदेशानुसारेण कार्यक्रमोऽयं प्रचलति। स्वागत भाषणम् उपस्थापनार्थम् अस्माकं सर्वेषाम् अत्यन्तं प्रियाः आचार्याः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य विभाग मुख्याः आसन्। इदानीं तु लब्धावसराः आचार्याः प्रमोद चंद्र मिश्र महोदयाः धन्याः। योगशास्त्रे काव्यशास्त्रे दर्शनशास्त्रे च कृतभूरि परिश्रमाः विद्वांसः सन्ति। बहुनां नवीनतत्त्वानाम् उद्घाटनं कृत्वा लोकोपकाराय एव सदा सर्वदा ते यतन्ति। भाषणम् उपस्थापयिष्यन्ति। अस्माभिः सह संयोजकत्वेन महामहिमशालिनः महान्तः कवयः युवानः विद्वांसः आचार्य सोमनाथ दास महोदयाः। ते तु इदानीं तिरुपति केन्द्रीय संस्कृत विश्वविद्यालये कार्यं कुर्वाणः सन्ति। अस्माभिः सह वादार्पणार्थमेव सहृदयवराः आचार्यः नृसिंह गुरुमहोदयाः अपि च मंगलाचरणम् उपस्थापयितुं सन्नद्धाः सन्ति। इदानीं तिरुपतीयाः आचार्य दुर्गाशरण रथ महोदयाः इदानीम् अस्माकं सविधे सन्ति। किन्तु तत् अतिरिच्य अद्य श्रोतृत्वेन ये सन्ति ते कदाचित् सुदक्ष्याः सन्ति। दिल्लीतः कन्याकुमारीं यावत् आचार्य अस्माभिः सह सन्ति। लाल बहादुर विश्वविद्यालय कुलदीप कुमार महोदयाः सन्ति। अस्माकं प्रियाः
संस्कृत विश्वविद्यालयस्य महामान्याः आचार्य सुकांत कुमार सेनापति महोदयाः सन्ति, आचार्य रंगनाथ मिश्र महोदयाः सन्ति, पूर्व कुलपतयः आचार्य राधा माधव दास महोदयाः सन्ति, संस्कृत साहित्यस्य तत्व निष्णातारः वरिष्ठाः अलंकारिका रघुनाथ पंडा महोदयाः सन्ति, अन्येपि बहवः विद्वांसः आचार्याः प्रशांत कुमार महला महोदय रायगंज विश्वविद्यालये सन्ति, विश्वविद्यालयात् एव समागताः सन्ति, अन्येपि बहवः आचार्याः बहु दरभंगातः शशिभूषण झा महोदयाः सन्ति, अस्माभिः सह अपि अस्माकं छात्रप्रवरः विश्वनाथ महतो महोदयः अपि अस्ति। इति सर्वेषां समवायेन अद्य कार्यक्रमस्य भविष्यति। शुभारंभ निमित्तम् अहम् अनुरुन्धे ये संयोजकाः सन्ति ते तु दुर्गाशरण महोदयानां मुखारविन्दात् नान्दीवैखरीम् उद्घाट्य कार्यक्रमं परिचालयन्तु। महोदयः रुचिश्चेतसि देवी अपहृत्य तमः सन्ततम् अर्थान् अखिलान् प्रकाशयतु। प्रमोदस्थानं यत् अंतर्जाल माध्यमेन इदानीं व्यासश्री परिवार पक्षतः 89तमः व्याख्यान परम कार्यक्रमः आयोज्यते। अत्र लब्ध प्रतिष्ठाः विद्वांसः वरप्रसाद मूर्ति महोदयाः मुख्य वक्तृरूपेण उपस्थिताः सन्ति। कार्यक्रमस्य बुद्धेश्वर षडङ्गी महोदयैः प्रदत्तं नववर्षस्य अभिनन्दनेन साकं सर्वेषां स्वागतं करोमि। अत्र 22,200 अयं प्रथमः कार्यक्रमः व्यासश्री परिवारस्य भवति। कार्यक्रमः शुभाय भवतु इति तत्र मनसि निधाय कार्यक्रमस्य अयमारम्भः वैदिक मंगलाचरणेन कर्तुं राष्ट्रीय संस्कृत विश्वविद्यालयस्य वेद विभागस्य अध्यापकेभ्यः दुर्गाशरण रथमहाभागेभ्यः निवेदयामि। श्री गुरुभ्यो नमः। हरिः ओम। नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतसवस्समीहसे यतो यतस्समीहसे ततो नो अभयं गुरु शन्नः कुरु प्रजाभ्यो यन्नः पशुभ्यः सुमित्र्यान आप ओषधयः सन्तु दुर्मित्र्यास्तस्मै वयन्तु विष्मः तच्चक्षुर्देवहीतं पुरस्ताच्छक्रमुच्चरोत पश्येम शरदः शतं जीवेम शरदः शतम् शृणुयाम शरदः शतं। हरिः ओम्। धन्यवादाः दुर्गाशरण रथमहाभागाः। इदानीं समागतानां समेषामपि अतिथीनां छात्राणां श्रोतॄणां स्वागतं विधातुम् आचार्याः डॉक्टर प्रमोदचंद्र मिश्र महाभागाः निवेद्यन्ते। धर्म राजतां नित्यं सरस्वती व्यासश्री परिवार पक्षतः अस्मिन् महनीये कार्यक्रमे माझे सर म्यूट कर दो। उपस्थितानां सर्वेषां स्वागत विधानार्थं प्रस्तुतोऽयं जनः कथिधातव्यम् इति नववर्षस्य स्वागतं आदौ कर्तव्यम्। अस्मिन् नवीने संवत्सरे मुख्यतः औचित्य सिद्धांत विषयकः कार्यक्रमः तत्र समुपस्थिताः जे विपस्थितः विद्वांसः नानाशास्त्र विशारदाः तेषां कृते नक्षरेषु
शुभे नवीन वर्षं सर्वेषां परमानंद प्रदायकं भवतु इति विचार्य वयं यस्मिन् कार्यक्रमे संलग्नाः तत्र जे अध्यक्षतां कुर्वन्ति अस्माकं सर्वेषां सुपरिचिताः किन्तु विश्ववन्दनीयाः आचार्याः हरे कृष्ण सत्पथि महोदयाः तेषाम् आदौ स्वागतं क्रियते मया। विवेकानंद बद्वाणी जेसां विश्वे समादृता स्वागतं स्वागतं तेषां श्री हरे कृष्ण धीमताम्। विवेकानंद बद्वाणी जेसां विश्वे समादृता समग्र विश्वे जेसां विद्वद्वरेण्यानां हरे कृष्ण सत्पथि महोदयानां वाणी विवेकानंदवत् समादृता इत्यहं कथं कथयामि। वयं पश्यामः एवं भूतः विद्वांसः अमेरिका देशं गतवन्तः तदा तेषां यत् भाषणम् आसीत् तत्र सर्वे प्रमुग्धाः अभवन्। विश्वस्य अनेकेषु वन्दनीयस्थलेषु ते आचार्याः समादृताः। मया तावत् अनुभूतं स्वकीयस्य अनुभवस्य अयं विषयः। महान्तः आचार्याः आसन् काव्यशास्त्रस्य ते भवन्ति रमारञ्जन मुखर्जी महोदयाः। एते तावत् कीर्तिमन्तः विद्वांसः। अस्माकं विश्वविद्यालये श्री जगन्नाथ संस्कृत विश्वविद्यालये आयोजितः आसीत्। यदा हरे कृष्ण सत्पथि महोदयाः स्वकीयं भाषणम् उपस्थापितवन्तः तदा ते सानन्दं स्वकीयात् आसनात् उत्थाय वान् रमारञ्जन मुखर्जी महोदयः भारतवर्षस्य सर्वे विद्वांसः यस्य भाषणं श्रुत्वा प्रहृष्टाः प्रमुग्धाः तादृशाः विद्वद्वरेण्याः अस्माकम् अत्र आध्यक्षं कुर्वन्ति। एतदेव अस्माकं सर्वेषां महतः पुण्यस्य प्रहर्षस्य च विषयः। अतः विवेकानन्दवद् वाणी जेषां विश्वे समादृता स्वागतं स्वागतं तेषां श्री हरे कृष्ण धीमताम्। विश्व संस्कृत प्रतिष्ठानस्य कार्यक्रमेपि वाणी तथा समादृता आसीत्। भूतानां अध्यक्षवर्याणां स्वागतं विधाय अद्य ये आधारपुरुषाः सन्ति स्वागतं विधीयते। जानन्ति भवन्तः विश्वविद्यालयस्य इमे श्री वरदप्रसाद मूर्ति महोदयाः आचार्याः भाषणम् एव अस्माकं सर्वेषाम् आनन्दाय प्रकल्पिष्यते नात्र संशयः। परमज्ञानिनस्ते अस्मिन् ज्ञानमण्डपे तेषां स्वागतं विधीयते मया। श्रीमद्वरदमूर्तीनां विज्ञानां शुद्धचेतसां स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। अद्य तस्य विचारं ते उपस्थापयिष्यन्ति। उच्यते औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्। खेमेन्द्रस्य यद् वचनं रससिद्धस्य काव्यस्य स्थिरं जीवितं यदि औचित्यं तदा अलङ्कारसिद्धस्य काव्यस्य औचित्यं किं जीवितं न भवति। नहि तद्विषये अपि प्रोक्तम् आचार्यैः खेमेन्द्र महोदयैः रसे च प्राहु औचित्यं व्यापि जीवितम्। औचित्यं कथं जीवितं तदेव अद्य वयं श्रोष्यामः। अपूर्वोऽयं सिद्धान्तः तस्य अनुचित्यादृते नान्यत् रसभङ्गस्य कारणम् इति यद् बीजम् आचार्य खेमेन्द्रेण
महान सिद्धांत उपस्थापित अंगानाम औचित्यम कथम जीवितम वर्तते गुणालंकारादीनां सर्वेषां तद विचारं श्रोतुं समागताः सन्ति भारतवर्षस्य महान्तः विद्वांसः औचित्येषां कृतं सम्प्रति औचित्य सिद्धांत रसं सहर्षं समेता विबुधा मुदाजे समागताभ्यास विचार भूमौ सुस्वागतं स्वागतमत्र तेषाम् स्वागतं सुस्वागतं विधाय सिद्धांतं श्रोतुं सर्वेषां मध्ये व्याघातं नोत्पादयितुम् अत्रैव विरमामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः आचार्याः। इदानीं नववर्षस्य अयं समयः उचितः समयः रसचर्चायाः शास्त्रचर्चायाः उचितः समयः यत्र नव उन्मेषशालिनी प्रज्ञायाः प्रतिभायाः विकासः अपेक्षितः अस्ति। अस्मिन् सन्दर्भे सर्वमपि उचितं प्रतिभाति। विदुषां समवायः उचितः एव अस्ति, अत्र छात्राणां समवायः उचितः एव अस्ति, साहित्यिकानां समवायः उचितः अस्ति। उचितस्य च यो भावः तदौचित्यं प्रचक्षते इति न्यायेन औचित्यं यद् वर्तते तत् सर्वम् अत्र प्रतीयते। अस्माकम् अलङ्कार सिद्धान्तः भवतु, रस सिद्धान्तः भवतु, गुण सिद्धान्तः भवतु, रीति सिद्धान्तः भवतु अथवा वक्रोक्ति सिद्धान्तः भवतु, यः कोऽपि सिद्धान्तः भवतु, एते सर्वेपि सिद्धान्ताः उचित गोलाकार वृत्ते तत्र निबद्धाः भवन्ति। औचित्यं विहाय किमपि तत्र न प्रसरति। सर्वत्र औचित्यम् एव अपेक्षते। रसस्य संदर्भे गुणानाम् औचित्यं, गुणानां संदर्भे रसौचित्यं, रीतीनाम् औचित्यम्, एतत् सर्वं तु अपेक्षितमेव अस्ति। औचित्य सिद्धान्तं पुरस्कृत्य अस्माकं सभा इदानीं प्रसरति। अत्र अस्माकं मार्गदर्शकाः आचार्याः गुरवः हरे कृष्ण शतपथी महाभागाः विद्यन्ते। तेषां प्रबोधन वचोभिः कार्यक्रमस्य अग्रेसारणं भवतु इति पुनः पुनः निवेदयामि आचार्येभ्यः गुरुभ्यः हरे कृष्ण शतपथी महाभागेभ्यः। धन्यवादाः। नमो नमः सर्वेभ्यः। नमो नमः। कृते नववर्षस्य अभिनन्दनं। वरप्रसाद मूर्ति महोदयानां कृते प्रणामः। रंगनाथन महोदयानां कृते नमस्काराः प्रणामः। प्रमोद चंद्र मिश्र महोदयानां कृते प्रणामः। अद्य अस्माकं ये अत्र कनिष्ठाः वरिष्ठाः प्रवीणाः तरुणाः साहित्यिकाः काव्यकाराः दार्शनिकाः उपस्थिताः सन्ति। सर्वेषां कृते प्रणामः नमस्काराः। पूर्वं सूचना प्रदत्ता रंगनाथन महोदयः पुनः प्रमोद चंद्र मिश्र महोदयेन सूचना प्रदत्ता सर्वैः एकस्य शब्दस्य बारम्बारम् उच्चारणं कृतं। नवोन्मेज्ञा नवीन वर्षम् इति प्रमोद चंद्र मिश्र महोदयेन उक्तं। बुद्धेश्वरेण नवीन शब्दस्य अपि बारम्बारम् उच्चारणं कृतम्। अतः इदं यत् नावीन्यम्, इयं या नवीनता, सा नवीनता कुत्र विद्यते? न विद्यते। साहित्ये एव नवीनत्वं विद्यते, काव्ये एव नवीनत्वं विद्यते। सर्वे नवा इवा भान्ति मधुमास इव द्रुमाः जदामणीयकतत्वम् इति पंडितराज जगन्नाथेन उक्तं रमणीयार्थ शब्द प्रतिपादकः काव्यम्। छन्नवतामुपैति तदेव रूपं रमणीयतायाः। यत् काव्ये वा अलङ्कार शास्त्रे वा रचनायां कदा सम्भवति? तदा एव सम्भवति यदा कृतं रस यदि भवेत् तर्हि रमणीय रीतिः भवेत् तर्हि रमणीयता, अलङ्कारः यदि भवेत् तर्हि रमणीयता। सत्यमेत। किन्तु
सत्यपि अलंकारे सत्यपि रसे सत्यामपि ऋतौ सत्यपि गुणे यदि औचित्यं नास्ति तर्हि औचित्येन विना रुचिं प्रतनुते नालंकृतिर्नो गुणः। एतदर्थम् औचित्य विचार चर्चायां भामहेन उक्तम् अलंकारास्त्वलंकाराः गुणा एव गुणाः सदा भवन्तु नाम गुणाः भवन्तु नाम अलंकाराः। औचित्यं रससिद्धस्य परं काव्यस्य जीवितम् रसे सारश्चमत्कारः रसस्य सन्निवेशनेन आनन्दः भवति काव्यस्य गौरव वृद्धिर्भवति काव्यस्य आत्मतत्त्वम् आगच्छति एतत् सत्वम्। किन्तु कौरव पाण्डवानां संग्राम समये यदि भगवान् व्यासः शृङ्गार रसस्य वर्णनं करोति तर्हि सः शृङ्गार रसः किं रुचिकरः भविष्यति। यद्यपि शृङ्गार रसः अस्माकं सर्वेषां कृते आनन्ददायकः रुचिकरः यदा आनन्दः जागर्ति तस्मिन् समये यदि कश्चन करुणरसस्य परिवेशनं करोति यथा वाल्मीकिना करुणरसस्य परिवेशनं रामायणे कृतं तर्हि किन्तु सः रसः आनन्दं वितनोति यथा स्थानं यथा कालं यथा समयं यथा पात्रं रसस्य अलंकारस्य गुणस्य रीतेः तत् सन्निवेशनं तत् सन्निवेशनं भवति औचित्यभित्तिकं सन्निवेशनं। तेन केवलं तस्य रसस्य गुणस्य आत्मत्वं भवति। तर्हि सौदैङ्गिकाः विचारयन्तु आत्मत्वम् अथवा औचित्यस्य आत्मत्वम् गुणस्य आत्मत्वम् अथवा औचित्यस्य आत्मत्वम् अलंकारस्य आत्मत्वम् अथवा औचित्यस्य आत्मत्वम्। तारभूताः नागार्जुन विश्वविद्यालयस्य भावी कुलपतयः अहं कथयामि अहं तु चिन्तयामि सर्वदा कथयामि यदा मम कृते कश्चन कुलपति शब्दस्य व्यवहारं करोति अथवा प्राक्तन कुलपति इति व्यवहारं करोति अहं कथयामि अन्ये ये अत्र उपस्थिताः ते सर्वे भावी कुलपतयः। अहं प्राक्तनः अथवा अधुनातनः अन्ये सर्वे भावी कुलपतयः। वरदापस्नन् मृत्युमहोदयाः सत्वरं कुलपतयः भवन्तु कुलस्य रक्षणं कुर्वन्तु संस्कृत कुलस्य रक्षणं कुर्वन्तु। केवलं लालसावशात् कुलपतयः भवन्तः न भवन्तु कुलस्य रक्षणभारमेव भवन्तः वहन्तु नो चेत् कुलक्षयः भविष्यति। बहवः कुलपतयः भवन्ति किन्तु कुलरक्षणं न भवति कुलक्षयः क्रमशः भवति तत्साहित्यं न भवति तत् काव्यं न भवति तत्तु अपरं किमपि भवति। अतः सर्वे भावी कुलपतयः अत्र विद्यन्ते तेषां सर्वेषाम् एव सान्निध्येन उद्यमेन कुलरक्षणं भवतु। औचित्यमेव रससिद्धस्य औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्। कंठे मेखलायाः परिधानेन रमणी रमणीया न भवति नितंब फलके हारस्य परिधानेन रमणी रमणीया न भवति पाणौ नूपुर परिधानेन रमणी रमणीया न भवति चरणे केयूर धारणेन रमणी रमणीया न भवति शौर्यवान् पुरुषः रिपोः पादतले पतनेन तस्य सौन्दर्य वृद्धिर्न भवति औचित्येन विना रुचिं प्रतनुते नालंकृतिर्नो गुणः। अतः वरदा प्रसन्न मूर्ति महोदयाः भवन्तः अस्माकं कृते वरदाः वरदातारः आनन्ददातारः कुतः प्रसन्नता भवतां सविदे विद्यते
मया भवन्तः बहुवारं दृष्टाः भवन्तः सहृदयाः साहित्यिकाः भवतां कृते यदा अद्य दर्शनं भवति पुनः क्षणं क्षणं यत् नवतामुपैति तदेव रूपं रमणीयतायाः अद्य भवतां रमणीयतायाः स्वरूपम् अहं पश्यामि चक्रवर्ती रंगनाथन महोदयानां रमणीयतायाः स्वरूपं पश्यामि सुकान्त रमणीयः दृश्यते अद्य सर्वे रमणीयाः सर्वे नवा इव भान्ति मधुमास इव द्रुमाः नवीन वर्षं वितनोतु हर्षं समेषां सर्वेषां सर्वासां बालकानां बालिकानां अध्यापकानां अध्यापिकानां अनुसंधातॄणां अनुसंधात्रीणां प्रवीणानां तरुणानां विदुषां विदुषीणां च इति भगवतः जगन्नाथस्य सविधे बारंबारं संप्रार्थ्य पुनरेकवारं व्यासश्री परिवार पक्षतः सर्वेभ्यः अभिनन्दनं विनिवेद्य विशेषतया वरदा प्रसन्न वरप्रसाद मूर्ति महोदयानां सविधे कृतज्ञताः विनिवेद्य विरमामि विस्तरात् धन्यवादाः नमस्काराः। धन्यवादाः आचार्याः गुरवः। इदानीं अस्माकं सविधे उपस्थिताः सन्ति डॉक्टर आचार्य वरप्रसाद मूर्ति महाभागाः विशिष्टाः साहित्यिकाः गवेषकाः कवयः समालोचकाः बहुवारम् अस्माकं व्याख्यानमालासु तेषां भाषणम् अस्माभिः श्रुतम्। इदानीम् औचित्य सिद्धान्तं पुरस्कृत्य स्ववचोभिः अस्मान् कृतार्थयन्तु इति निवेदयामि पुनः पुनः। आचार्यः तथा ओंकार प्रभवं सर्वं त्रैलोक्यं सचराचरम् ओमित्येव परं रूपं हृत्पद्मे च व्यवस्थितम् अहिंसा प्रथमं पुष्पं पुष्पमिन्द्रियनिग्रहः सर्वभूतदया पुष्पं क्षमा पुष्पं विशेषतः शांति पुष्पं तप पुष्पं ध्यान पुष्पं तथैव च सत्यम् अष्टविधं पुष्पं विष्णोः प्रीतिकरं भवेत्। सत्यम् अष्टविधं पुष्पं विष्णोः प्रीतिकरं भवेत्। या स्मर्यमाणा श्रेयांसि सूते ध्वंसयते रुजः तामभीष्टफलोदारकल्पवल्लीं स्तुवे शिवाम्। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सनिधिं सनिधिं क्रियात्। सर्वेभ्यः सहृदय प्रवरेभ्यः मदीयानि भूयांसि नमांसि समुल्लसन्तु। व्यासश्री परिवार सदस्येभ्यः विद्वद्वर्येभ्यः अहं सादरं सप्रश्रयं च मदीयांसि नमांसि विज्ञाप्यन्ते। तत्र मान्यतमाः महामहिमशालिनः तत्र भवन्तः श्रीमन्तः महाकवयः विंशे शताब्दे एकविंशे च शताब्दे संस्कृत कवितायाः कीर्ति पताकाः सर्वत्र प्रसारितवन्तः
तत्र भवन्तः श्रीमन्तः हरे कृष्ण सतपति महोदयाः तेभ्यः अहं साञ्जलिभरम् अहं मम नमस्कारान् निवेदयामि। स्वागतवचोभिः अस्मान् सर्वान् आहूतवतां तत्र भवतां प्रमोदचन्द्र मिश्र महोदयानां चरणारविन्दयोः नमांसि। ऑडियो न श्रूयते। श्रूयते खलु सोमनाथ? श्रूयते, मम कृते श्रूयते। सोमनाथ महोदय, सञ्चालक महोदय, श्रूयते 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 सेनापति महोदयानां किमपि स्पष्टं श्रूयते, स्पष्टं श्रूयते। धन्यवादः। सर तत्र भारतदेशस्य विविध कोणेभ्यः अन्तर्जालमाध्यमेन सञ्चाल्यमानायाम् अस्यां व्याख्यानमालायां भागं ग्रहीतुं समागतेभ्यः सुहृद्वरेभ्यः मदीयानि भूयांसि नमांसि पदे पदे समुल्लसन्तु। तत्र नेटवर्क गड़बड़ भवति, न श्रूयते। आदौ मूर्ति महोदय। आम् सुकान्त महोदय, तत्र ध्वनि न श्रूयते। श्रूयते श्रूयते। इदानीं श्रूयते। आम् सुकान्त महोदय, सम्यक् श्रूयते? श्रूयते। एवं श्रूयते मध्ये मध्ये इदानीं श्रूयते। अत्र आदौ अभिवन्द्याः नितरां धन्यवादार्हाः कार्यक्रमस्य अस्य आधारपुरुषाः श्रीमन्तः सहृदयप्रवराः बुधेश्वर षडङ्गी महोदयाः। तेभ्यः अहं मदीयान् प्रणामान् निवेदयामि। तत्र नूतन वर्षे संप्रविष्टे, प्रत्यग्रे वर्षे संप्रविष्टे सोत्साहं कार्यक्रमान् सञ्चालयन्ति व्यासश्री परिवार सदस्याः। तेभ्यः सर्वेभ्यः हार्दान्यभिनन्दनानि ज्ञापयामि अस्मिन् अवसरे। तत्र काव्यशास्त्रं नाम किम्? अस्मिन् शास्त्रे के वादाः प्रवर्तन्ते इति बालानां सुखबोधाय किञ्चित् आदौ प्रस्तूयते। अलङ्कारशास्त्रं, काव्यशास्त्रं, काव्यालङ्कारशास्त्रं, रसशास्त्रं, रसोपनिषत्, साहित्यशास्त्रं, क्रियाकल्पः, काव्यमीमांसा इति बहुधा बहुभिः कीर्त्यमानं प्रकीर्त्यमानं एतत् शास्त्रं काव्यशरीरं, काव्यात्मानं, काव्यगुणान्, काव्यालङ्कारान् सोपपत्तिकं सप्रमाणं विशदीकरोति। काव्य अकाव्य विवेचन मार्गं च उपदिशति। काले काले शास्त्रमेतत् नवीनान् सिद्धान्तान् उपपादयत् वाङ्मय क्षेत्रे अनितर साधारणं स्थानं समलङ्करोति। शास्त्रेऽस्मिन् गुणालङ्कार रसपरकाः सिद्धान्ताः
शास्त्रान्तरेष्वेव अत्रापि सूक्ष्मेक्षिकतया विवेचिताः संदृश्यन्ते। अलंकार अतिरिक्त गुण रीति रस ध्वनिपरकाः सिद्धान्ताः अत्र निरूप्यन्ते। यथा प्रतिपाद्यमानानाम् अलंकाराणां प्राधान्यम् उपलक्ष्य प्रमाण प्रमेयादि पदार्थ निरूपण परस्यापि गौतमीय शास्त्रस्य पदार्थानुमान पर्यायस्य न्यायस्य अथवा तर्कशास्त्रस्य प्राधान्यम् अनुलक्ष्य न्यायशास्त्र व्यपदेशः इव अलंकार शास्त्र व्यपदेशः अत्र प्रवर्तते। अत्र अलंकार शास्त्रे संप्रदायाः अथ कति संप्रदाय विशेषाः शास्त्रेस्मिन् समुल्लसन्ति इति जिज्ञासायां षट् संप्रदायाः प्रथन्ते। रस संप्रदायः आदिमः अस्ति। अलंकार संप्रदायः द्वितीयः अस्ति। रीति संप्रदायः तृतीयः अस्ति। वक्रोक्ति संप्रदायः तुरीयः अस्ति। ध्वनि संप्रदायः पंचमः। औचित्य संप्रदायस्तु षष्ठः। एते संप्रदायाः काव्य तत्व विवेचकैः काव्यात्मवाद विषय रूपाः काव्यात्मवाद विषयकाः संप्रदायाः इति प्रकीर्तिताः। तत्र अलंकार शास्त्रे विश्वकोशः इति बहुधा बहुभिः प्रकीर्त्यमानं शास्त्रम् अथवा वेदः नाट्यशास्त्रम् अथवा नाट्यवेदः सर्वेषां संप्रदायानाम् आकरः विद्यते। सर्वेषां षण्णां संप्रदायानां बीजभूताः सिद्धान्ताः भरतमुनिना नाट्यशास्त्रे निहिताः सदृश्यन्ते। अतः नाट्यवेदः अथवा नाट्यशास्त्रम् अलंकारशास्त्रस्य विश्वकोशः इति प्रकीर्त्यते। तत्र इदानीं भाषायां भूषायां च नितराम् औचित्यम् अपेक्ष्यते। औचित्यविहीनं भाषणं तु सहृदेभ्यः नैव रोचते। औचित्य संप्रदायस्य तकः आचार्यः तत्र भवान् क्षेमेन्द्रः। क्षेमेन्द्रेण विरचित औचित्य विचार चर्चा अयमेव ग्रन्थः औचित्य संप्रदायस्य आधारभूतः ग्रन्थः। औचित्याकृते रसभरित काव्यस्य पुष्टिः उत्कर्षः वा
न स्यात्। औचित्यच्युताः गुणालंकार रीति रसादयः सर्वेपि काव्यस्य अपकर्षकाः एव भवेयुः, न तु उत्कर्षकाः। उचितं प्राहुराचार्याः सदृशं किल यस्येत्, उचितस्य च यो भावस्तदौचित्यं प्रचक्षते इति क्षेमेन्द्रः औचित्यस्य लक्षणं लक्षयति। औचित्यतत्त्वान्वेषिणः आलंकारिक शिरोमणयः क्षेमेन्द्राचार्यात् बहोः कालात् प्रागेव बहवः तत्र दृष्टिं निधाय सिद्धान्तान् प्रतिपादयामासु। तेषु रससंप्रदायस्य प्रतिष्ठापकः आचार्यः। षट् संप्रदायेषु आदिमः संप्रदायः कः? रससंप्रदायः। तस्य रससंप्रदायस्य प्रतिष्ठापकः आचार्यः कः? साक्षात् भरतमुनिः। न तत्शास्त्रं न तत्शिल्पम् इति तदेव अयमेव नाट्यवेदः इति गच्छते। पंचमः वेदः कः इत्युक्ते आलंकारिकाणां दृष्टौ नाट्यवेदः पंचमः वेदः, तदेव नाट्यशास्त्रम्। तत्र भरतमुनिः आदिमः अस्ति। भरतमुनेः परं ध्वनिसिद्धान्तस्य संस्थापकः आचार्यः आनन्दवर्धनः। तस्य नासीद् आनन्दवर्धनः, सः आनन्दवर्धनाचार्यः उल्लेखनीयः। यद्यपि भरतमुनिः नाट्यशास्त्रे साक्षात् औचित्यपदं न प्रयुङ्क्ते, तथापि औचित्यसम्बन्धान् सर्वान् विषयान् नाट्यशास्त्रे प्रस्तावितवान्। यथा अपेसलोऽपि वेशस्तु न शोभां जनयिष्यति, मेखलारसबन्धश्च हास्यायैव उपजायते। अपेसलोऽपि वेशस्तु न शोभां जनयिष्यति, मेखलारसबन्धश्च हास्यायैव उपजायते इति। अमुमेव अभिप्रायं क्षेमेन्द्रः भन्यन्तरेण प्रतिपादयति। कंठे मेखलया नितंबफलके तारेण हारेण वा, पाणौ नूपुरबन्धनेन चरणे केयूरपाशेन वा, शौर्येण प्रणतेरुतो करुणया नायान्तिके हास्यताम्, औचित्येन रुचिं प्रदनुते नालंकृतिर्नो गुणः। औचित्येन विना रुचिं प्रतनुते न अलंकृतिः न गुणः। किंच भरतमुनिः नाट्यशास्त्रे समुल्लिखति, स्पष्टं समुल्लिखति औचित्य विषये। किं तत्?
वयोनुरूप प्रथमस्तु वेशः वेशानुरूपश्च गति प्रचारः गति प्रचारानुगतं च पाठ्यं पाठ्यानुरूपश्च पाठ्यानुरूपः अभिनयश्च कार्यः आंगिक वाचिक आहार्य सात्विक रूपाणां चतुर्विधानां अभिनयानां तत्र औचित्यं प्रतिपादयति भरतमुनिः अस्यां कारिकायां। वयोनुरूपः प्रथमस्तु वेशः वेशानुरूपश्च गति प्रचारः गति प्रचारानुगतं च पाठ्यं पाठ्यानुरूपश्च अभिनयश्च कार्यः इत्येवं निर्दिशन् भरतमुनिः औचित्य संप्रदायस्य उद्भावकत्वेन मे भासते। आनंदवर्धनाचार्यः ध्वनिकारः आनंदवर्धनाचार्यः पुनः भरतमुनेरपि किंचिदग्रे गत्वा काव्ये रसपरिपोषणाय विभावौचित्यम् अनुभावौचित्यम् संचारी भावौचित्यम् स्थायी भावौचित्यम् रसौचित्यम् अलंकारौचित्यम् इत्यादीनि विविध प्रकारकाणि औचित्यानि प्रपञ्चयति। तत्र भवान् आनंदवर्धनाचार्यः स्वकीये ध्वन्यालोके तृतीये उद्योति। अनौचित्याद्रुते नान्यत् रसभंगस्य कारणम् प्रसिद्धौचित्यभंगस्तु रसस्य उपनिषत्परा इति औचित्य सिद्धान्तस्य मूलभूतः सिद्धान्तः। एषा कारिका बीजभूता अस्ति औचित्य सिद्धान्तस्य। अनौचित्यात् ऋते नान्यत् रसभंगस्य कारणम् प्रसिद्धौचित्यबन्धस्तु रसस्य उपनिषत्परा इति अनौचित्यस्य रसभंगहेतुत्वम् औचित्यस्य तु रसतत्व प्रकाशकत्वं च प्रतिपादयति ध्वनिकारः आनंदवर्धनाचार्यः। तथा आनंदवर्धनाचार्येण उपपादितेन औचित्य अनौचित्य विचारेण प्रभावितः सन् आचार्यः क्षेमेन्द्रः औचित्य संप्रदायं प्रवर्तयामास इति मे मतिः। भरतमुनिना प्रभावितः आनंदवर्धनाचार्येण च नितरां प्रभावितः आचार्यः क्षेमेन्द्रः औचित्य संप्रदायं प्रवर्तयामास इति मे मतिः। ममटाचार्यस्तु वक्तृवाच्य प्रबन्धानाम् औचित्येन क्वचित् रचनावृत्तिवर्णानाम् अन्यथात्वमपीष्यते इति काव्ये वक्त्राद्यौचित्यस्य प्राशस्त्यं निरूपितवान्। अलंकारशास्त्रे वाग्देव्याः अवतारत्वेन प्रकीर्त्यमानः ममटाचार्यः। वक्त्राद्यौचित्यवशात् दोषोऽपि गुणः क्वचित्
इति तत्र सिद्धान्तस्य कञ्चित् भागम् अपि सः अग्रे कथयति। वक्त्राद् औचित्यवशात् दोषोऽपि गुणः क्वचित् इति काव्यप्रकाशे मम्मटाचार्यः प्रब्रवीति। एवं तत्र क्षेमेन्द्राचार्यात् प्राक्तनाः आचार्याः अपि औचित्य विषये सूक्ष्मेक्षिकतया स्वकीयां दृष्टिं प्रसारितवन्तः इति निश्चप्रच। एतं तत्र प्राक्तनैः आचार्यवर्यैः उद्भावितस्य औचित्यतत्त्वस्य विस्तृतं स्वरूपम् उपपाद्य काव्ये नानाविधैः औचित्यैः रसोत्कर्षः जायते इति सिद्धान्तं प्रतिष्ठापयति औचित्य विचार चर्चायां सोदाहरणम् इति। तत्र औचित्य विचार चर्चायां बहु प्रकारकाणि उदाहरणानि प्रस्तौति, बहु प्रकारकाणि प्रत्युदाहरणानि च प्रस्तौति। तत्र अध्येतारः औचित्य विचार चर्चां पठित्वा ते अवगमिष्यन्ति इति उदाहरण प्रत्युदाहरणानाम् उदाहरणानि अत्र न मया प्रस्तूयन्ते। एवं तत्र प्राक्तनैः आलङ्कारिक शिरोमणिभिः औचित्यतत्त्वस्य विस्तृतं स्वरूपं तत्र विचारितं, तथा नानाविधैः औचित्यैः एव रसस्य पुष्टिः तुष्टिश्च भवति इति क्षेमेन्द्रः अपि सम्यक् विश्वसति। एवं औचित्य संप्रदायः अलङ्कारशास्त्रे षष्ठ संप्रदायत्वेन महीयते। एवं नाट्यशास्त्रं न केवलं रससंप्रदायस्य, अलङ्कारसंप्रदायस्य, रीतिसंप्रदायस्य, ध्वनिसंप्रदायस्य एतेषां संप्रदायानां सर्वेषामपि तत्र आकरः इति मम अभिप्रायः। एते संप्रदायाः अवश्यम् अध्येतृभिः सम्यक्तया ज्ञातव्याः, विवेचनीयाः, उदाहरण प्रत्युदाहरण पुरस्सरम्। अतः उदाहरणानि प्रत्युदाहरणानि च औचित्य विचार चर्चां पठित्वा ज्ञास्यन्ति इति अहं मदीयं भाषणं विरमामि। धन्यवादः। सोमनाथ दास महोदयः। धन्यवादाः आचार्याः। अतीव संक्षेपेण रससिद्धान्तकर्तुः भरतमुनेः नाट्यशास्त्रात् प्रारभ्य पुनः पुनः तत्र औचित्यसिद्धान्तस्य क्रमिकविकासं प्रदर्श्य क्षेमेन्द्रस्य औचित्यसिद्धान्तं भवन्तः अतीव संक्षेपेण मार्मिकतया प्रकाशितवन्तः। वस्तुतः यदा अस्माभिः अलङ्कारशास्त्रस्य अध्ययनं क्रियते तस्मिन् सन्दर्भे अस्माकं पुरतः तत्त्वं तत्र प्रतिभाति। उत्कर्षाधायकं तत्त्वं, द्वितीयं तत्त्वं भवति स्वरूपाधायकं तत्त्वं, तथा आत्मतत्त्वम् इति अस्माभिः उच्यते। स्वरूपाधायकतत्त्वे रसः भवति,
रसस्य सम्बन्धः ध्वनिना साकं भवति, अनुमानसिद्धान्तेन साकमपि भवति। अनुमानसिद्धान्तः, ध्वनिसिद्धान्तः, रससिद्धान्तः इति सिद्धान्तत्रयं कदाचित् ध्वनितत्त्वम् आश्रित्य एव प्रतिपादितं वर्तते। एतत् स्वरूपाधायकं तत्त्वम् आश्रित्य प्रतिपादितम् इत्यपि वक्तुं शक्यते। यदा उत्कर्षाधायक तत्त्वानां चर्चा क्रियते तस्मिन् सन्दर्भे अपि तत्त्वत्रयम् अस्माकं पुरतः भाति। एकं द्वितीयं भवति रीतितत्त्वम्। एतत् तत्त्वत्रयं तत् कदाचित् वक्रोक्तेः अन्तर्गततया अपि परिमापयितुं शक्यते। वक्रोक्तेः तत्र परिधौ गुणाः, अलङ्काराः, रीतयः अन्तर्भवन्ति इत्यपि वक्तुं शक्यन्ते। एवम् उत्कर्षाधायक तत्त्वानि स्वरूपाधायक तत्त्वपोषकतया अङ्गीक्रियन्ते। रसस्य पोषकतया एते गुणालङ्कार रीतयः अङ्गीक्रियन्ते। उत्कर्षहेतवः प्रोक्ताः गुणालङ्कार तत्त्व रीतयः इति तत्र विश्वनाथ कविराजेन साहित्यदर्पणे अङ्गीकृतमस्ति। एवं एतेषां सम्बन्धः रसेन सह, रसस्य सम्बन्धः एतैः सह। परस्परस्थापना सन्दर्भे कवीनां कृते काव्य संसारे कविरेकः प्रजापतिः यथास्मै रोचते विश्वं तथेदं परिवर्तते परिकल्प्यते इति वक्तुं न शक्यते। तत्र कवीनां रचना सन्दर्भेपि तेषां कृते केचन नियमाः अवश्यं पालनीयाः। तत्र अलङ्कारस्य पालनं, तत्र अलङ्कारशास्त्रमेव तदर्थं निर्मितं वर्तते। तत्र यदा ते रचनां कुर्वन्ति तदा स्वेच्छया यस्य कस्यापि वर्णना कर्तुं यथा कथञ्चित् ते तत्र ओजो गुण व्यञ्जक वर्णानां सन्निवेशनं कर्तुं ते न शक्नुवन्ति। तैः तत्र माधुर्य व्यञ्जकाः वर्णाः एव औचित्यं भवद्भिः बहु समीचीनतया प्रतिपादितम् एतत् सर्वम्। तत्र औचित्यस्य विषये आनन्दवर्धनेन पुनः एकं तत्र उक्तं, वाच्यानां वाचकानां च यदौचित्येन योजनं रसादि विषयेण एतत् मुख्यं कर्म महाकवेः इति। रसादि विषयेण एव वाच्यानां भवतु, वाचकानां वा भवतु, अलङ्काराणां वा भवतु, गुणानां रीतीनां वा यस्य कस्यापि तत्र वर्णनं भवतु, तद् औचित्येन एव योजनं यद् भवति तदेव महाकवेः मुख्यं कर्म भवति। पुनश्च तत्र कविशिक्षा इति ग्रन्थे जयमङ्गलाचार्यः लिखति, औचित्यं श्लाघ्यते यत्र कविता जीवितोपमम्। औचित्यं तत्र जीवितायते इति उच्यते। कवयः तत् अजानन्तः कथं स्युः कीर्तिभाजनम्। यदि औचित्यं न जानन्ति, यथा स्वेच्छया किमपि लिखन्ति, तर्हि कथं ते कीर्तिभाजनं भवन्ति। तत्र उच्यते, तत्र गुणालङ्कार सन्निवेशनं कृत्वा कीर्तिं प्रीतिं च प्राप्नुवन्ति कवयः इति उच्यते। यदि औचित्यं न जानन्ति, विना औचित्यं विना न रुचिं प्रतनुते इति उच्यते। अलङ्काराः अपि रुचिं न तत्र रुचिं प्रयच्छन्ति इत्यर्थः। एवं कविशिक्षायां लिखति, औचित्यं श्लाघ्यते तत्र कविता जीवितोपमम्। कवयः तद् अजानन्तः कथं स्युः कीर्तिभाजनम् इति तत्र जयमङ्गलाचार्यः कविशिक्षायां वदति। वक्रोक्तिजीवितकारः अपि तदपि वदति। आञ्जस्येन स्वभावस्य महत्त्वं येन पोष्यते प्रकारेण तदौचित्यम् उचित। युद्धक्षेत्रे यदा तत्र अयं युद्धक्षेत्रे दुःशासनस्य मरणादनन्तरं तस्य पत्नी किं वदति, तत्र रणक्षेत्रे करुण दृश्य क्रन्दनावसरे शृङ्गारस्य चित्रणं करोति कविः। एवं तत्र रसः न उच्यते, तत्र औचित्यस्य कदाचित् हानिः भवति। वरप्रसादमूर्ति महाभागैः एकम् उक्तं, तत्र वक्त्राद्य औचित्यवशात् दोषोऽपि गुणः क्वचित् इति तत्र काव्यप्रकाशकारस्य वचनं भवद्भिः उद्धृतं। तस्मिन् सन्दर्भे साहित्यदर्पणे एव विधेयाविमर्श दोषं प्रदर्श्य
दोषस्य सन्निवेशने तत्र अलङ्कारे अव्याप्तिर्नाम दोषः लक्षणदोषः आगच्छति इति साहित्यदर्पणकारः तत्र खण्डनं करोति। तस्मिन् सन्दर्भे उदाहरणं ददाति। यक्कारो ह्ययमेव मे यदरयस्तत्राप्यसौ तापसः स्वप्यत्रैव निहन्ति राक्षसकुलं जीवत्यहो रावणः दिग्दिक् चक्रजितं प्रबोधितवता किं कुम्भकर्णेन वा स्वर्गग्राम टीका विलुण्ठन मृतोत्सनैः किमेभिर्भुजैः इत्यस्मिन् श्लोके विधेयाविमर्श दोषः दर्शितः। अतः अस्मिन् श्लोके दोषः अस्ति। अतः अदोषौ इति यदि वदामः अस्य काव्यत्वमेव स्वीकर्तुं न शक्यते, प्रत्युत ध्वनिकाव्यत्वेन अस्य अङ्गीकारः क्रियते, अस्य अङ्गीकारः भवति। अत्र विधेयाविमर्श दोषः अस्ति, परन्तु दोषः कदाचित् गुणायते। किमर्थम् इत्युक्ते रावणः अत्र वक्ता, अनुवाद्यम् अनुक्त्यैव न विधेयम् उदीरयेत् इति न्यायः। अनुवाद्यांशः आदौ वक्तव्यः, तदनन्तरं विधेयांशः वक्तव्यः इति वाक्यनियमः अस्ति। परन्तु अत्र अनुवाद्यम् अनुक्त्वा विधेयम् आदौ उक्त्वा अनुवाद्यांशम् अनन्तरं वदति रावणः। कथं वदति इत्युक्ते तस्य विक्षिप्त मानसं तत्र विक्षिप्त मनः कारणात् तस्य परिवारवर्गाः स्वजनाः सर्वे मृताः। कस्यचित् जनस्य एवं प्रकारेण यदि सम्पूर्णः देशः भ्रष्टः नष्टः अस्ति, सः कथं विधेयांशः कः अनुवाद्यांशः कः इति कथं वदिष्यति। वक्तुः दृष्ट्या अत्र विधेयाविमर्श दोषः गुणायते इति कदाचित् समालोचकाः अपि वदन्ति। एतदेव औचित्यं, वक्त्रादि दृष्ट्या कदाचित् अयं दोषः गुणायते इति तत्र सिद्धान्तः अस्ति। सर्वेपि तत्र सिद्धान्ताः सर्वाण्यपि तत्त्वानि व्यापकतया औचित्यबलये एव तिष्ठन्ति। अस्मिन् सन्दर्भे तत्र औचित्यस्य व्यापकता विषये महामहोपाध्यायाः कुप्पुस्वामी शास्त्रीवर्याः आन्ध्रप्रदेशीयाः एव वर्तन्ते। तैः एकः ग्रन्थः लिखितः। तस्य ग्रन्थस्य नाम भवति हाईवेज एंड बाईवेज ऑफ लिटररी क्रिटिसिज्म इन संस्कृत। अस्मिन् ग्रन्थे तैः एकं रेखाचित्रं प्रदर्शितं। तैः उच्यते औचित्यम् अनुधावन्ति सर्वे ध्वनिरसोन्नयाः गुणालङ्कृतिरीतीनां नयाश्चेत् ऋजुवाङ्मयाः इति तैः सिद्धान्तः उपस्थापितः। तत्र एकं रेखाचित्रमपि तैः प्रदर्शितम्। एकं वलयम् आदौ स्थापितं, वलयान्तः एकं त्रिभुजाकारं त्रिभुजं वृत्तं त्रिभुजं चित्रं स्थापितं। त्रिभुजस्य प्रत्येकस्मिन् कोणे तत्र आदौ अनुमान सिद्धान्तं, रस सिद्धान्तं, ध्वनि सिद्धान्तं तत्र स्थापितवन्तः। तदन्तः पुनः एकं वलयं कृतवन्तः। तद् वलयं तं वलयं तत्र वक्रोक्तिरूपेण कल्पितवन्तः। तस्मिन् वलयेपि पुनः एकं त्रिभुजं स्थापितवन्तः। तस्मिन् त्रिभुजे एकस्मिन् कोणे तत्र अलङ्कार सिद्धान्तः, पुनः अपरस्मिन् कोणे रीति सिद्धान्तः, पुनः तृतीय कोणे गुण सिद्धान्तः स्थापितः। एवं प्रकारेण रसः अलङ्कारः, रीतिः, गुणः इति एतत् त्रयं तत्र वक्रोक्त्यन्तर्गततया कल्पितं। सा वक्रोक्तिः औचित्यबलये वर्तते, पुनः तत्रापि रसबलये वर्तते वा ध्वनि तत्त्वबलये वर्तते। ध्वनि तत्त्वस्यापि कोण त्रिभुजः यः वर्तते तत्रापि रसः, ध्वनिः, पुनः अनुमान सिद्धान्तः इति एतत् त्रयमस्ति। एतत् सर्वम् अपि पूर्णतया एकस्मिन् औचित्यबलये स्थापितम्। अतः औचित्यं विना किमपि तत्र न प्रचलति अलङ्कारवाङ्मये, पुनश्च सहृदयानां रसास्वाद सन्दर्भे। एवं पुरस्कृत्य भवतां बहुमूल्यं भाषणम् अस्माभिः श्रुतम्। आचार्य वृद्धेश्वर षडङ्गी महाभागाः भ्रातरः बहु श्रमं तादृशस्य व्याख्यानस्य आयोजनं कुर्वन्ति। बहूनां विदुषां तत्र आह्वानं कुर्वन्ति। भवादृशाः विद्वांसः अत्र आगत्य अस्मान् प्रबोधयन्ति इति एतत् अस्माकं कृते गौरवस्य विषयः। अस्माकं कृते तत्र ज्ञानप्राप्त्यर्थं मार्गदर्शनं ददाति। एवं भवतां कृते पुनः पुनः कृतज्ञताः विनिवेद्यन्ते। पुनः इदानीं वयं सर्वे कार्यक्रमस्य अन्तिमसोपाने भवामः। समागताः ये अतिथयः सन्ति, भवादृशाः आचार्याः, अस्माकं गुरवः, अस्माकं मार्गदर्शकाः, अत्र स्वागतभाषणं दत्तवन्तः आचार्याः प्रमोदचन्द्र मिश्र महाभागाः, अन्ये सुकान्तकुमार सेनापति महाभागाः, तेषां सर्वेषामपि विदुषां पुनश्च समुपस्थितानां सर्वेषामपि छात्राणां कृते
कृतज्ञताः धन्यवादांश्च समर्पयितुम् अहं निवेदयामि। गुरु नहीं तर्हि आचार्याः बुद्धेश्वर षडङ्गी महोदयाः एव संयोजकाः कार्यक्रमस्य, ते सर्वेभ्यः धन्यवादं प्रयच्छन्तु इति प्रददतु इति अहं निवेदयामि। धन्यवादाः आचार्य सोमनाथ दास महोदयः। औचित्य संप्रदाय मूलरीकृत्य संक्षिप्तं त्रात्मकं व्याख्यानम् आचार्याणां मुखारविन्दाद्वयम् तस्यापि सम्यक्तया उद्घाटित आचार्येण सोमनाथ दास महोदयेन। आगामिनी भानुवासरे वयं पुनश्च श्रोष्यामः वक्रोक्ति सिद्धान्तमुररीकृत्य तत्र जयपुर परिसरतः केन्द्रीय संस्कृत विश्वविद्यालयस्य जयपुर परिसरतः समागमिष्यन्ति आचार्य रमाकान्त पाण्डेयवर्याः। ते वक्रोक्ति सिद्धान्तमुररीकृत्य अस्माकं पुरस्तात् व्याख्यानम् उपस्थापयिष्यन्ति। अद्य ये आचार्याः सन्ति तेषां कृते तु वस्तुतः दातुम् असमर्थाः। इमे नागार्जुन विश्वविद्यालयस्य कुलपतयः सन्ति, संस्कृत विभागस्य अध्यक्षाः सन्ति। सर्वत्र भारतवर्षे संस्कृतस्य प्रचाराय प्रसाराय सदा सर्वदा एव गृहीतव्रताः आचार्याः सन्ति। आचार्याः वरप्रसाद मूर्ति महोदयाः सह तेषां पर्यालोचनं जातं, दर्शनं जातं शास्त्रीय आचार्याः तु मार्गदर्शकाः भवन्ति। तेषां तलस्पर्शिता अस्माभिः दृष्टा। अस्माकं सौभाग्यात् अद्यते समागताः सन्ति। प्रारम्भिककालः एव दिग्दर्शनं कृतं यत् भरतमुनि आदौ औचित्यस्य उपरि एव वक्तव्यम् उपास्थापयति, यत् आधारीकृत्य परवर्तिनि पर्याये ध्वनिकारः अनुचित्यादृतेनान्यरसभङ्गस्य कारणमिति उक्तवान्। तदनन्तरम् आचार्य ममटोपि औचित्यस्य उपरि पूर्णतया एव दृष्टिं पातयामास। अन्ये ये अलङ्कारिकाः हेमेन्द्रस्य पूर्ववर्तिनः परवर्तिनश्च मुररीकृत्य एव पर्यालोचनं कृतवन्तः, किन्तु स्पष्टतया औचित्यम् एव रसस्य जीवातभूतं तत्त्वम् इति स्पष्टतया ते न उद्घोषितवन्तः। आचार्याः नागार्जुन विश्वविद्यालयस्य वरिष्ठाः आचार्याः महोदया तत्रैव अस्माकं दृष्टिम् अनयत्। चिन्तयन्तु, यथा ध्वनिकारेण उक्तं यत् असक्नुवद् व्याकर्तुं ऋतयः सम्प्रवर्तिताः, तथैव औचित्य सिद्धान्तस्य विचारः बहुकालात् अर्थात् अलङ्कारशास्त्रस्य आदिमकालात् अन्तिमं यावत् अस्ति, किन्तु स्पष्टतया औचित्यमेव रसस्य जीवितम् इति न केनापि उद्घोषयत। एतदर्थम् अयं प्रयासः कृतः, हेमेन्द्रस्य प्रयासः। औचित्यं विना किमपि न तावत् काव्यं, व्यवहारोऽपि औचित्यम् अतिरिच्य न तिष्ठति। काव्यजगतः सर्वत्रैव औचित्यं वर्तते, औचित्यस्य गुरुत्वं वर्तते इति आचार्यैः सम्यक् उपस्थापितं। तेषां मार्गदर्शनेन वयं तावत् गृहीता कृतकृत्याः। अस्माकं ये श्रोतारः सन्ति यूट्यूब् मध्ये सन्ति, अत्रापि साक्षात् नवीनवर्षस्य प्रारम्भिककाले एतादृशानां व्याससदृशानाम् आचार्याणां मुखारविन्दात् औचित्यमुररीकृत्य यद् व्याख्यानम् अस्माभिः श्रुतं तेन वयं कृतकृत्याः। अतः व्यासश्रीपरिवारपक्षतः तेषाम् आचार्याणां चरणतले भक्तिपुष्पाञ्जलिं धन्यवादात्मिकाम् एव समर्पयामि। अन्याः हरेकृष्ण सत्पथि महोदयाः अस्माकं तु गुरवः, अस्माकं कल्पवटतुल्य आचार्याः, ते तु आदौ तदेव उपस्थापितवन्तः यत् नवीनवर्षस्य प्रारम्भे यदि औचित्य ज्ञानं न स्यात् कदाचित् वयं सामाजिकाः भवितुं नार्हाः। एतदर्थम् औचित्य तत्त्वमुररीकृत्य अद्य व्याख्यानं यत् प्रवर्तते तद् व्याख्यानं तु सर्वेषां कृते मार्गदर्शकं स्यात् इति तैः उक्तं। तेषाम् आशीर्वादः सदा सर्वदा वर्षते। अतः
निर्दिष्टम औचित्यम ऊरीकृत्य इदानीं सभायाः अंतिम घटे तेषां गुरूणामपि चरणारविन्दे धन्यवाद पुष्पाञ्जलिं समर्पयामः। आचार्य प्रमोद चंद्र मिश्र वर्याः मधुमधुरया गिरा अस्माकं पुरस्तादेव स्वागत वाक्यम् औचित्यस्य महत्त्वं च उपस्थापितवन्तः। ते तु साक्षात् औचित्यस्य प्रतिमूर्तिरूपाः। कुत्र किम् औचित्यम् अपेक्ष्यते आचार्य सम्यक्तया जानन्ति। अतः तादृश आचार्य अस्माकं गुरव मार्गदर्शकाः सन्ति। वयं सर्वे हर्षान्विताः भवामः। तेषां गुरूणामपि चरणकमले धन्यवाद पुष्पाञ्जलिं व्याहरामः। अद्य मंगलाचरणम् उपस्थापयितुं समागतः दुर्गाशरण रथ महोदयः अद्य तु संयोजकत्वेन अस्माकं प्रियः कनिष्ठ भ्रातरः सदा सर्वदा नित्योद्योगिनः अतएव विराः पंडित विराः ये भवन्ति सोमनाथ दास वर्याः। तेषां कृते अपि धन्यवाद वाक्यं व्याहरामः। अलं बहुना धनंजय महोदयाः सन्ति सदा सर्वदा अस्माकं समाचारं नीत्वा वृत्तपत्रे उद्घोषयन्ति दूरदर्शने अपि उद्घोषयन्ति। अतः तेषां कृते अपि धन्यवाद वाक्यं व्याहरामः। किं वदामि येषां तु सहृदयता सदा सर्वदा अस्मान् प्रोत्साहयति ते भवन्ति अस्माकं श्रोतृमण्डले स्थिताः वरिष्ठाः विदग्धाः सहृदयाः विद्वांसः। आचार्य राधा माधव दास महोदयाः, आचार्य रघुनाथ पंडा महोदयाः, आचार्य प्रशांत कुमार मोहला महोदयाः, अस्माकं तु साक्षात् मार्गदर्शक आचार्य सुकांत कुमार सेनापति महोदयाः, आचार्य कुलदीप कुमार महोदयाः, आचार्य सावित्री सत्पथी महोदया, आचार्य बहवः आचार्याः अत्र सन्ति। सर्वेषां नाम तु इदानीं न स्वीक्रियते। आचार्य रंगनाथन महोदयाः वरिष्ठाः अलङ्कारिकाः। तेभ्यः सर्वेभ्यः एव एकेनैव वाक्येन व्यासश्री परिवारपक्षतः वयं सर्वे अस्य परिवारस्य सदस्याः। अतः तत्र धन्यवादस्य आवश्यकता नास्ति। केवलम् औपचारिकदृष्ट्या भवतामपि कृते धन्यवाद वाक्यं व्याहरामि। सर्वेषां पाठस्य कालः समागतः। आचार्य उमाकान्त पंडा महोदय वैदिकं शान्तिपाठम् उपस्थापयिष्यन्ति। इदानीं वयं शान्तिपाठं करिष्यामः। आचार्य उमाकान्त पंडा महोदय। उमाकान्त पंडा महोदयः न सन्ति वा? न सन्ति न? दुर्गा अस्ति वा? अस्तु, दुर्गापि नास्ति। ओम द्यौ शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्ति सर्वं शान्ति शान्तिरेव शान्ति क्षमा शान्तिरेधि। ओम शान्ति शान्ति शान्ति। ओम सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणं कामयन्त्र वयं सर्वे एव शान्तिपाठं करिष्यामः, प्रार्थनां करिष्यामः। भगवतः चरणसमीपे यथा अस्माकं विश्वं करुणामुक्तं स्यात् तापमुक्तं स्यात्। अनम्यूट कुर्वन्तु। सर्वे भवन्तु सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् ॐ प्रहर्षस्य विषय अस्माकं व्यासश्री परिवारस्य अन्यतमा सदस्या अस्माकं कनिष्ठा भगिनी प्रतिभा पुरस्कारेण सभाजिता अस्ति श्वेतपद्मा सत्पथी। नैकः शुभेच्छा।